दासीभूतसमस्तदेवनताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। जय बोलो महालक्ष्मी माता की, जय बोलो महालक्ष्मी माता की, बोलो महालक्ष्मी माता की, जय बोलो महालक्ष्मी माता की। अग्निर्नपादकृत्तिकाः नक्षत्रम् देवमिन्द्रियम् इदमासाम् विचक्षणम् अविरासम् जुहोदन यस्य भान्तिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः स कृत्तिकाविरभिसम्पदानः अग्निर्नो देवस्य विदे दधातु। लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेवनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। जय बोलो महालक्ष्मी माता की, सर्वमङ्गलमाङ्ग। दैवी स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जगादवेशजम् सं नो अस्तुर्दिपदे सं चतुष्पदे नवं शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्चभूयम् उदामृतत्वस्येदानः यदन्नेनादिरोहति एतावानस्य महिमा अदोऽद्याजागस्य पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोऽर्धोदयेत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वम् चिक्रामतु सासनानसने अभि तस्मादश्वा अजायन्त एकेजो भयादतः यजमान आयुस्तेजो दधाति। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते। जय बोलो महालक्ष्मी माता की, जय बोलो महालक्ष्मी। लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेवनताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। जय बोलो महालक्ष्मी माता की। लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेवनताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धभवद्ब्रह्मेन्द्रगङ्गाधराम्